श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रीङ्कारमन्त्रसर्वस्यायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 4 अध्यायं 7 संसारतत्त्वविचारम्। मच्छण्डिकायै व्यासोवाच इत्याकर्ण्यवचस्तासां धर्मपुत्र प्रतापवान् विमर्शकरो चित्ते किं कर्तव्यं मयाधुना हास्योऽहं मुनिवृद्धेषु भविष्यामि यद्य संगमात् अहङ्कारादितं प्राप्तं दुःखं नात्र विचारणा मूलं धर्मविनाशस्य प्रथमं यदहङ्कृतिः मूलं संसारवृक्षस्य यतः प्रोक्तो महात्मभिः दृष्ट्वा मौनं समादाय न स्थितोऽहं समागतं वाराङ्गनागणं जुष्टं तेनासं दुःखभाजनम् उत्पादिता तथा नार्यो मया धर्मव्ययेन वै तास्तु मां बाधितुं वृत्ताः कामार्था प्रमदोत्तमाः ऊर्णनाभिरिवाद्याहं जालेन स्वकृतेन वै बद्धोऽस्मि सुदृढेनात्र किं कर्तव्यं मतः परं यदि चिन्तां समुत्सृज्य त्यजाम्यबलायिमाः शप्त्वा पृष्ठा व्रजिष्यन्ति सर्वभग्नमनोरथाः मुक्तोऽहं सञ्चरिष्यामि विजने परमं तपः तस्मात् क्रोधं समुत्पाद्य त्यक्ष्यामि सुन्दरीगणं। व्यासोवाच इति सञ्चिन्त्य मनसा मुनिर्नारायणस्तदा विमर्शमकरोच्चित्ते सुखोद्बाधनसाधने द्वितीयोऽयं महाशत्रुः क्रोध दुःखदां सर्वभूतानां नरकारमदीर्घिकां यदाग्निघर्षणाज्जातः पादपं प्रदहेत् तथा देहोत्पन्नस्तथा क्रोधो देहं दहति दारुणः। व्यासोवाच इति सञ्चिन्त्य मानं तं भ्रातरं दीनमानसं उवाच वचनं तथ्यं नरो धर्मसुधोऽनुजः। नरोवाच नारायण महाभाग कोपं यच्च महामते शान्तं भावं समाश्रित्य नाशयाहङ्कृतिं परां पुराहङ्कारदोषेण तपो नष्टं किलावयोः सङ्क्रामच्चाभवत्ताभ्यां भावाभ्यामसुरेण दिव्यवर्षसहस्रं तु प्रह्लादेन व्यासोवाच इति तस्य वच श्रुत्वा शान्तोऽभूत् धर्मनन्दनः। जनमेजयोवाच संशयोऽयं मुनिश्रेष्ठ प्रह्लादेन महात्मना विष्णुभक्तेन शान्तेन कथं युद्धं कृतं परा कृतवन्तौ कथं युद्धं नरनारायणावृषि तापसौ धर्मपुत्रौ द्वौ सुशान्तमानसौ समागम कथं जातः तयोः दैत्यसुतस्य च सङ्ग्रामस्तु कथं ताभ्यां कृतस्तेन महात्मना प्रह्लादोऽप्यति धर्मात्मा ज्ञानवान् विष्णुतत्परः नरनारायणौ तद्वत् तापसौ सत्त्वसंस्थितौ तेन ताभ्यां समुद्भूतं वैरं यदि परस्परं तदा तपसि धर्मे तादृशैर्न जितं चित्तं क्रोधाहङ्कारसंवृतं न क्रोधो न जितं च मात्सर्यमहङ्कारं कुरं विना अहङ्कारात् समुत्पन्नाः कामक्रोधादयः किल वर्षकोटिसहस्रं तु तपकृत्वाति दारुणम् अहङ्कारं कुरे जाते व्यर्थं भवति सर्वथा यथा सूर्योदये जाते तमोरूपं न तिष्ठति अहङ्कारां कुरस्याग्रे तथा पुण्यं न तिष्ठति प्रह्लादोऽपि महाभाग हरिणा समयुध्यत तदा व्यर्थं कृतं सर्वं सुकृतं किल भूतले नरनारायणौ शान्तौ विहाय परमं तपः कृतवन्तौ यथा युद्धं क्व मादृशानाञ्च का वार्ता मुनेऽहङ्कारसंक्षये अहङ्कारपरित्यक्तो न कोऽप्यस्ति जगत्त्रये न भूतो भविता नैव यस्त्यक्तो
तस्तेन सर्वथा मुच्यते लोहनिगडैः बद्धकष्टमवयैस्तथा अहङ्कारनिबद्धस्तु न कदाचित् विमुच्यते अहङ्कारवृतं सर्वं जगत्स्थावरजङ्गमं मध्येव हि संसारे तिष्ठामूत्र प्रदूषिते ब्रह्मज्ञानं कुतस्तावत् संसारे मोहसंवृते मतं मीमांसकानां वै सम्मतं पादिसुव्रत महान्तोऽपि सदा युक्ताः कामक्रोधादिभिर्मुने मादृशानां कलाव कटकं कुण्डलं चैव सुवर्णसदृशं भवेत् अहङ्कारोद्भवं सर्वं ब्रह्माण्डं सचराचरं पटस्तन्तु वश प्रोक्तः तद्वियुक्त कथं भवेत् मायागुणैः त्रिभिः सर्वं रचितं स्थिरजङ्गमं सतृणस्तम्भपर्यन्तं का तत्र परिदेवना ब्रह्मा विष्णु तथा रुद्रः ते चाहङ्कारमोहिताः ब्रह्मन्त्यस्मिन् महाघाते संसारे नृपसत्तम वसिष्ठनारदाद्याश्च मुनयो ज्ञानिनः परं तेऽपि भूता संसरन्ति संसारेऽस्मिन् पुनः पुनः न कोऽप्यस्ति नृपश्रेष्ठ त्रिषु लोकेषु देहभृतं ये बिर्माया गुणैर्मुक्तः शान्त आत्मसु न मुञ्चति नरं सर्वं देहवन्तं नृपात्तम अधीत्य वेदशास्त्राणि पुराणानि विचिन्त्य च कृत्वा तीर्थाटनं दानं ध्यानं चैव सुरार्चनं करोति विषयासक्तः सर्वं कर्मं च सौरवत् विचारयति नो पूर्वं काममोहमदान्वितः कृते युगेऽपि त्रेतायां द्वापरे गुरुनन्दन विद्धोरात्रास्ति च धर्मोऽपि काकताद्य कालौ पुनः स्पर्धा सदैव सद्रोहो लोभामर्षौ च सर्वदा एवं विदोति संसारे नात्र कार्या विचारणा साधवो विरला लोके भवन्ति कथमत्सराः जितक्रोधो सजिता जितेन्द्रिया सदाचारा जितं थैर्भुवनत्रयं दुनोमि पादकं स्मृत्वा पितुर्मम महात्मनः कृतस्तपस्विनः कण्ठे मृतसर्पो ह्यकं विना अतस्तस्य मुनिश्रेष्ठ भविता किं ममाग्रतः न जाने बुद्धिसम्मोहात् किं वा कार्यं भविष्यति मधु पश्यति मूढात्मा प्रपातं नैव पश्यति करोति निन्दितं कर्म नरकान्न बिभेति च कथं युद्धं पुरावृत्तं विस्तरात्तद्वतस्व मे प्रह्लादेन यदा चोग्रं नरनारायणस्य वै प्रह्लादस्तु कथं यातः पादालात् तद्वतस्व मे सारस्वते महातीर्थे पुण्ये कृतवन्तौ तथा युद्धं हेतुना केन मानद वैरं भवति वित्तार्थं धारार्थं वा परस्परं एषणारहितौ कस्मात् चक्रतु प्रदनं महत् प्रह्लादोऽपि च धर्मात्मा ज्ञात्वा देवो सनातनौ कृतवान् स कथं युद्धं नरनारायणौ मुनि एतद्विस्तरतो ब्रह्म ज्ञरोतु श्रोतुमिच्छामि कारणम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रायां संहितायां चतुर्थस्कन्धे अहङ्कारावर्तन वर्णनं नाम सप्तमोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।